ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः। ॐ श्रीहनुमते नमः। ॐ शनैश्चराय नमः। ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहं। नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम्। एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम। पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करी पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः। आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः। ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः। सर्वतः सर्वदा पातु हनुमच्छनि देवता। ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः। नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः। नासिकायां महातेजा वक्त्रे वाग्मितदायकः। जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा। दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः। स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः। हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु। कट्यां कपिवरः पातु जानुनी कालनायकः। जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः। पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ। रक्तं मासं च मे पातु मारुतिः सङ्कटापहः। अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः। मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ। गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं। शनिदोषं महाघोरं नाशयेत् पवनात्मजः। साढे साति भयं घोरं ढय्यादोषसमुद्भवम्। हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन। यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति। वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा। भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात्। कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करं। भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः। अञ्जनागर्भसम्भूतं सीताशोकविनाशनं। रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम्। नमः सूर्यसुतायै छायाहृदयनन्दन। नमो मारुतपुत्राय रामदूताय धीमते। कालदोषहरं देवं कर्मबन्धविमोचनं। हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये। अष्टसिद्धिप्रदातारं नवग्रहाभयापहं। सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं। मन्दगत्यै नमस्तुभ्यं नीलवर्णाय धीमते। भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः। फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः। हनुमच्छनि कवचं सर्वरक्षाकरं शुभम्। तस्य पीडा विनश्यन्ति ग्रह
धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम्। ओमस्य श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः। ॐ श्रीहनुमते नमः। ॐ शनैश्चराय नमः। ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहं नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम्। एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करी पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतो वतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यः शाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करं भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनं रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम् नमः सूर्यसुतायै वछाया हृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनं हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं
श्रद्धा भक्ति समन्वितः हनुमच्छनि कवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनि देवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्य प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहम् नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करि पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करम् भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनम् रामभक्तं महावीर्यं वन्देऽहं पवनात्मजं नमः सूर्यसुतायैव छायाहृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते
क्लेशहरं देवं कर्मबन्धविमोचनम् हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्यै नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहं नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करी पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र
गच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यः शाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करं भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनं रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम् नमः सूर्यसुतायै वछाया हृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनं हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्यै नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति पराङ्मुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहम् नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करि पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहु मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षा
कार्तिकं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं दैयादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करम् भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनम् रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम् नमः सूर्यसुतायैव छायाहृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनम् हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्ते नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहं नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करि पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु
देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं त्रय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करं भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनं रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम् नमः सूर्यसुतायै वछाया हृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनं हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्यै नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति पराङ्मुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहम्
नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करी पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदृष्टिं भयङ्करम् भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनम् रामभक्तं महावीर्यं वन्देऽहं पवनात्मजं नमः सूर्यसुतायैव छायाहृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनम् हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्ते नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक्
दिवि शाश्वतम्। ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः। ॐ श्रीहनुमते नमः। ॐ शनैश्चराय नमः। ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहं। नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम्। एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम। पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करी पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः। आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः। ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः। सर्वतः सर्वदा पातु हनुमच्छनि देवता। ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः। नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः। नासिकायां महातेजा वक्त्रे वाग्मितदायकः। जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा। दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः। स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः। हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु। कट्यां कपिवरः पातु जानुनी कालनायकः। जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः। पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ। रक्तं मासं च मे पातु मारुतिः सङ्कटापहः। अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः। मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ। गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं। शनिदोषं महाघोरं नाशयेत् पवनात्मजः। साढे साति भयं घोरं ढय्यादोषसमुद्भवम्। हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन। यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति। वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे। स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा। भूतप्रेतपिशाचाश्च डाकिन्य शाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात्। कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करं। भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः। अञ्जनागर्भसम्भूतं सीताशोकविनाशनं। रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम्। नमः सूर्यसुतायै वछाया हृदयनन्दन। नमो मारुतपुत्राय रामदूताय धीमते। कालदोषहरं देवं कर्मबन्धविमोचनं। हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये। अष्टसिद्धिप्रदातारं नवग्रहाभयापहं। सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं। मन्दगत्यै नमस्तुभ्यं नीलवर्णाय धीमते। भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः। फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः। हनुमच्छनि कवचं सर्वरक्षाकरं शुभम्।
धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्य प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम्। ओमस्य श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः। ॐ श्रीहनुमते नमः। ॐ शनैश्चराय नमः। ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहम् नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम्। एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करि पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करम् भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनम् रामभक्तं महावीर्यं वन्देऽहं पवनात्मजं नमः सूर्यसुतायैव छायाहृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनम् हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं
श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ओमस्य श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहं नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करी पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान् रक्षको भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे महाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेतपिशाचाश्च डाकिन्यशाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदिष्टिं भयङ्करं भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनं रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम् नमः सूर्यसुतायै वछाया हृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते
कालदोषहरं देवं कर्मबन्धविमोचनम् हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्ते नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम् ॐ श्रीहनुमच्छनैश्चररक्षा कवचस्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः श्रीहनुमान् शनैश्चरौ देवते सर्वदुःखनिवारणार्थे जपे विनियोगः ॐ श्रीहनुमते नमः ॐ शनैश्चराय नमः ध्यायेद्वज्रतनुं देवं रक्तवर्णं दयानिधिं गदापर्वतहस्तं तं रामदूतं नमाम्यहम् नीलाम्बरधरं देवं छायापुत्रं भयङ्करं दण्डहस्तं विशालाक्षं शनिं वन्दे शनैश्चरम् एकतः पवनसूनुश्च अन्यतः सूर्यनन्दनः उभौ भक्तहितार्थाय रक्षां कुरुतां मम पूर्वे मां पातु हनुमान् दक्षिणे पातु भास्करि पश्चिमे पातु शनिदेवो उत्तरे मारुतात्मजः आग्नेयां पातु रामदूतो नैऋत्यां कालरूपधृत् वायव्यां पातु कपिश्रेष्ठो ऐशान्यां सूर्यनन्दनः ऊर्ध्वं पातु महावीरः अधस्तात् शनिरव्ययः सर्वतः सर्वदा पातु हनुमच्छनि देवता ललाटे पातु मे वीरः भ्रूमध्ये भक्तवत्सलः नेत्रयोः सूर्यपुत्रश्च कर्णयोः कपिनायकः नासिकायां महातेजा वक्त्रे वाग्मितदायकः जिह्वायां रामनामस्थो हनुमान् पातु सर्वदा दन्तान् पातु शनिश्चैव कण्ठं पातु महाबलः स्कन्धयोः पवनसूनुः बाहू मे दण्डधारकः हृदये पातु रामेष्टो नाभौ सूर्यसुतोऽवतु कट्यां कपिवरः पातु जानुनी कालनायकः जङ्घे पातु महावेगो गुल्फौ पातु ग्रहेश्वरः पादौ मे पातु नित्यं तु भक्तरक्षापरायणौ रक्तं मासं च मे पातु मारुतिः सङ्कटापहः अस्थीनि शनिदेवश्च प्राणान् पातु कपीश्वरः मनशोकं भयं दुःखं दारिद्र्यं रोगसङ्कटं नाशयेता महात्मानौ भक्तानां हितकारकौ गृहपीडा ग्रहक्लेशो दुःस्वप्नं शत्रुपीडनं शनिदोषं महाघोरं नाशयेत् पवनात्मजः साढे साति भयं घोरं ढय्यादोषसमुद्भवम् हनुमत्स्मरणादेव नश्येत् सूर्यनन्दन यत्र यत्र स्थितो भक्तो हनुमान्
प्रक्षपो भवेत् तत्र तत्र शनिर्देवः सौम्यभावं प्रयच्छति वनदुर्गे वहाघोरे राजद्वारे रणाङ्गणे स्मृतिमात्रेण देवौ तौ रक्षां कुरुतः सदा भूतप्रेत पिशाचाश्च डाकिन्य शाकिनीस्तथा पलायन्ते क्षणेनैव हनुमद्भीषणस्वनात् कृष्णवर्णं महाकायं दीर्घदृष्टिं भयङ्करम् भक्तानां मङ्गलं कुर्यात् शनिदेवो दयानिधिः अञ्जनागर्भसम्भूतं सीताशोकविनाशनम् रामभक्तं महावीर्यं वन्देऽहं पवनात्मजम् नमः सूर्यसुतायैव छायाहृदयनन्दन नमो मारुतपुत्राय रामदूताय धीमते कालदोषहरं देवं कर्मबन्धविमोचनम् हनुमन्तं शनिं चैव वन्दे भक्तार्थसिद्धये अष्टसिद्धिप्रदातारं नवग्रहाभयापहं सर्वसङ्कटनाशार्थं हनुमन्तं नमाम्यहं मन्दगत्ते नमस्तुभ्यं नीलवर्णाय धीमते भक्ताभीष्टप्रदातारं शनिं वन्दे पुनः पुनः फलश्रुति यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः हनुमच्छनिकवचं सर्वरक्षाकरं शुभम् तस्य पीडा विनश्यन्ति ग्रहदोषाक्षयं गता शत्रवो नाशमायान्ति रोगायान्ति परामुखा धनं धान्यं सुखं पुत्रान् यशः कीर्तिं च विन्दति हनुमच्छनिदेवाभ्यां प्रसन्नाभ्यां न संशयः साढे साति भयं नास्ति नास्ति ढय्या समुद्भवः हनुमत्कृपया नित्यं शनि सौम्यः प्रजायते अन्ते विष्णुपदं याति शिवलोकं च दुर्लभम् भक्त्या युक्तो नरः सम्यक् मोदते दिवि शाश्वतम्